संस्कृतालङ्कारिकाणां सामान्यपरिचयः। संस्कृतालङ्कारिकाणां सामान्यपरिचयः। भरतमुनिः भारतस्य पौराणिकः नाट्यकलाचार्यः सङ्गीतशास्त्रज्ञः च आसीत्। तस्य नाट्यशास्त्रं विश्वविख्यातमेव। यूरोप्यदेशेष्वपि अस्य कलाचातुर्यव्यापृता दृश्यते। जर्मन् आङ्ग्लेयसाहित्ये नाटककर्तृषु अस्य योगदानं दृश्यते। भारतीयनाट्यकलायाः अलङ्कारशास्त्रसाहित्यसङ्गीतकलायाः च पिता भरतमुनिरेव। सोऽयं क्रिस्तपूर्वं द्विशतकस्य क्रिस्त्वनन्तरं द्विशतकस्य च मध्ये जीवितमधारयत् इति गवेषकाः वदन्ति। भरतमुनिना विरचितं कलाविश्वविज्ञानकोशं भवति नाट्यशास्त्रं। कश्मीरदेशस्य कश्चन प्रशस्तः वैयाकरणः काव्यशास्त्रनिपुणः चासीत् भामहः। यद्यपि दण्डिनः समकालिकत्वं केचन गवेषकाः वदन्त्यपि सोऽयं महात्मा दण्डिनः पुरोवर्ती क्रिस्तोः 7मे शतके जीवितमधारयत्। दण्डि वामन उद्भट रुद्रडादयः अलङ्कारस्य प्राधान्यमङ्गीकृत्य तदुपजीव्य साहित्यमण्डलं जाज्वलयामास। भामहस्य आलङ्कारिकं ग्रन्थतल्लचं भवति काव्यालङ्कारं। सोऽयं वररुचेः प्राकृतप्रकाश इति प्राकृतव्याकरणस्य व्याख्यां रचितवान्। वररुचिः संस्कृतस्य सुप्रसिद्धः वैयाकरणः आसीत्। Please subscribe to my channel for interesting videos like this. Thank you very much. We will meet soon on another mission.